प्रथमं श्रीधरं विद्याद्वितीयं रघुनायकं तृतीयं रामचन्द्रं च चतुर्थं रावणान्तकं पञ्चमं लोकपूज्यं च षष्ठमं जानकीपतिं सप्तमं वासुदेवं च श्रीरामं चाष्टमं तथा नवमं दूर्वादलश्यामं दशमं लक्ष्मणाग्रजम् एकादशं च गोविन्दं द्वादशं सेतुबन्धनम् द्वादशैतानि नामानि यः पठेत् श्रद्धयान्वितः अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम् अरण्ये चैव संग्रामे अग्नौ भयनिवारणम् ब्रह्महत्यासुरापानं गोहत्यादिनिवारणम् सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणम् ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः अश्वमेधशतं पुण्यं ब्रह्मलोके गमिष्यति इति श्रीस्कन्दपुराणे उत्तरखण्डे श्री उमामहेश्वर संवादे श्रीरामद्वादशनामस्तोत्रम् सम्पूर्णम्।